ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्ये ॐ नमः शिवाय। ॐ श्रीगुरुभ्यो नमः। मोगिलचर्लवेणुगोपालदत्तात्रेय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्री दामोदर स्वामिने नमः। श्री दामोदर स्तोत्रम्। सिन्धुदेशोद्भवो विप्रो नाम्ना सच्चौरतः सुधीः विरक्तः इन्द्रियादेभ्यस्त्यक्त्वा पुत्रगृहाधिकम् वृन्दावने स्थितः कृष्णमादराध निःश्वसच्चव्रतो विप्रो निर्जने अव्यग्रमानसः कार्तिके पूजयामास प्रीत्या दामोदरं नृप तृतीयेऽग्निसकृद्भुक्ते पत्रं मूलं फलं तदा पूजयित्वा हरिं स्तौते प्रीत्या दामोदराभिधम्। सत्यव्रत उवाच नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियोलुखले दावमानं परामृष्टमत्यन्ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुग्मं रुजन्तं करं भोजयुग्मेन शान्तसातङ्कनेत्रं मोहस्यासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं वरं देवदेही च मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदन्ते वपुर्नादगोपालबालं सदा मे मनस्य विरास्तां किमन्यै इदन्ते मुखम्बोजमत्यन्तनीलैर्वृतं कुन्तलैः स्निग्धवक्त्रैश्च गोप्या मोहस्तुम्बितं बिम्बरक्ताधरं मे मनस्या विरास्तामलं लक्षलाभैः नमो देव दामोदरानन्त विष्णो प्रसीद प्रभो दुःखजालाब्धिमग्नं कृपादृष्टिवृष्ट्यातिदीनं च रक्षा गृहाणे च मामज्ञमेवाक्षिदृश्यं कुबेरात्मजौ वृक्षमूर्ते च यद्यत्त्वया मोचतौ मोचितौ भक्तिभाजौ कृतौ च तदा प्रेम भक्तिं स्वकाम्ये प्रयच्छ नमोक्षे ग्रहो मे दामोदरेह नमस्ते सुधाम्ने पुरदीप्तधाम्ने तदान्तस्तविश्वस्य धाम्ने नमस्ते नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यं। नारद उवाच सच्चव्रतद्विजस्तोत्रं श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये शनकैरभूत् इति श्रीमहापुराणे सच्चव्रतकृत दामोदरस्तोत्रं सम्पूर्णम्। ॐ श्रीकृष्णाय नमः। ॐ श्री दामोदराय नमः। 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 ॐ श्रीकृष्णाय नमः।
ఓం శ్రీ దామోదరాయ నమః. ఓం శ్రీ కృష్ణాయ నమః. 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 ఓం శ్రీ దామోదరాయ నమః. శ్రీ దామోదరాష్టకం. నమామీశ్వరం సచ్చిదానందరూపం లసత్కుండలం గోకులే భ్రాజమానం యశోదాభియోలోకలధావమానం పరమృష్టమత్యంతతో ధృత్య గోప్య రుదంతం ముహుర్నేత్రయుగ్మం రుజంతం कराम्भोजयुग्मेन सादङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठस्थितग्रैव दामोदरं भक्तिबद्धम् इति दृक्स्वलीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्तमाख्यापयन्तं तदीयेषु ताज्ञेषु भक्तैर्जितत्वं पुनः प्रेमतस्तं शतावृत्तिं वन्दे वरं देवमोक्षं न मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदन्तेव पूर्णादगोपालबालं सदा मे मनस्या विरहस्तां किमन्ये इदन्ते मुखाम्बोजमत्यन्तनीलैर्वृतं कुन्तलैस्निग्धरक्तैश्च गोप्या मुहुस्तुम्बितं बिम्बरक्तधरं मे मनस्या विरास्तं बलं लक्षलाभैः नमो देवदामोदरानन्त विष्णो प्रसीद प्रभो दुःखजालाब्धिमग्नं कृपादृष्टिवृष्ट्यादिदीनं बतानु गृहाणे च माम् अज्ञमेध्यक्षिदृश्यः कुबेरात्मजौ बद्धमूर्त्यैव यद्वत् त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेम भक्तिं स्वकं मे प्रयच्छ नमोक्षेग्रहो मेऽस्ति दामोदरेह नमस्ते स्तुदाम्ने स्फुरद्दीप्तिदाम्ने त्वदीयोदरायाध विश्वस्य दाम्ने नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यम् इति श्रीमद्पद्मपुराणे श्रीदामोदराष्टकं सम्पूर्णम्। लोका समस्ता सुखिनो भवन्तु. लोका समस्ता सुखिनो भवन्तु. लोका समस्ता सुखिनो भवन्तु. ओम शांति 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 स्वस्ति।